ॐ वेदेषु पुरुषं सूक्तं पुराणेषु च वैष्णवं भारते भगवद्गीता धर्मशास्त्रेषु मानवम्। नमः सर्वेभ्यो। नाम्नाहं पायल्दास् अस्मि। अहं तिरुपतिस्थ राष्ट्रीयसंस्कृतविश्वविद्यालये शिक्षाशास्त्री द्वितीयवर्षे पठन्नस्मि। इदानीम् अहं किञ्चित् श्रीमद्भगवद्गीतायाः 15 अध्यायस्य विषये वदामि। अस्य अध्यायः पुरुषोत्तमयोगः नाम्नापि कथ्यते। पुरुषोत्तमः नाम पुरुषेषु उत्तमः पुरुषोत्तमः। पुरुषोत्तमः कः? भगवान् श्रीकृष्णः। सः अत्र अवदत्, आदौ ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अर्थात् अत्र अश्वस्थवृक्षः सामान्यवृक्षः नास्ति। अत्र अश्वस्थवृक्षः संसाररूपी अश्वस्थवृक्षः अस्ति। अस्य संसाररूपी अश्वस्थवृक्षस्य शाखा ऊर्ध्वभागे नास्ति, अपि तु अधःभागे अस्ति। अस्य मूलम् ऊर्ध्वभागे अस्ति। एवं च एषः अश्वस्थवृक्षः अव्ययम् अस्ति, अर्थात् न व्ययम् इति अव्ययम्, अविनाशी अस्ति। अस्य विनाशः कदापि न भवति। एषः अविनाशी अस्ति। एवम् अस्य वृक्षस्य पर्णानि वेदसदृशी अर्थात् छन्दांसि वेदसदृशी अस्ति इत्यर्थं। यः अस्य अश्वस्थवृक्षस्य स्वरूपं जानाति सः एव वेदवित् अर्थात् वेदज्ञः अस्ति। न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलमसङ्गशस्त्रेण दृढेन छित्त्वा। अस्य संसाररूपी अश्वस्थवृक्षस्य रूपं नास्ति, अर्थात् अस्य कोऽपि साक्षात् रूपं नास्ति। कोऽपि अस्य रूपस्य विषये ज्ञातुं न शक्नुवन्ति। न तु अस्य आदिः अस्ति, न तु अन्तः, न तु अस्य सम्प्रतिष्ठा स्थितिः अस्ति। अस्य आदि नास्ति, अन्तः नास्ति, प्रतिष्ठा अपि स्थितिः अपि नास्ति। सुदृढमूलम् अर्थात् दृढमूलयुक्त अस्य वृक्षस्य मूलं दृढमस्ति। किमर्थमित्युक्ते मूलं तु ऊर्ध्वभागे अस्ति। अस्य वृक्षस्य मूलम् अर्थात् परमात्मा परमेश्वरः परं ब्रह्म, तस्य मूलं तु सुदृढम् अस्ति। यः वैराग्यरूपकशस्त्रेण षड्रिपवः माया षड्रिपवः अर्थात् काम क्रोध लोभ मोह मद मात्सर्य षड्रिपवः मायां छेदनं करोति, सः एव भगवत्प्राप्तुं कर्तुं शक्नुवन्ति। सः एव परमपदं प्राप्नोति। इतोपि कः परमपदं प्राप्तुं शक्नुवन्ति? नाम निर्माणमोहा जितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामः द्वन्द्वैर्विमुक्तः सुखदुःखसङ्गैर्गच्छन्त्यमूढाः पदमव्ययं तत्। निर्माणमोह अर्थात् यः मानमोहवर्जितः अस्ति। निर्गतः मानमोहः निर्माणमोहः। यस्य पार्श्वे किमपि आसक्तिः एव नास्ति। जितसङ्गदोषः यः आसक्तिरूपदोषं जयं कृतवान्। यः अध्यात्मनित्या अध्यात्म कस्य अध्यात्म? परमात्मायाः अध्यात्मः। अर्थात् यः परमात्मायाः स्वरूपविषये यः सदा सर्वदा ज्ञानरतः अध्ययनरतः। विनिवृत्तकामः यः कामादपि निवृत्तः। सुखदुःखसङ्गैः द्वन्द्वैर्विमुक्तः सुखदुःखसङ्गैः अपि यः सुखदुःखरूपकद्वन्द्वैः अपि विमुक्तः अभवत्। अर्थात् यस्य पार्श्वे न सुखमस्ति न दुःखमस्ति,
अर्थात् सुखदुःखम् अस्ति चेदपि सः न तु सुखस्य अनुभवं कर्तुं शक्नुवति न तु दुःखस्य, समानस्थितिमेव। उभयोः परिस्थितौ समानं स्थितिमेव, न तु सुखः न तु दुःखः। सः एव अमूढः। अमूढः नाम न मूढाः, अमूढाः। नया तत्पुरुषसमासः भवति अत्र। मूढः अर्थात् मूर्खः, परन्तु अमूढः अर्थात् ज्ञानी। सः एव ज्ञानी परमपदम् अर्थात् परमेश्वर श्रीकृष्णस्य पदं प्राप्तं कर्तुं शक्नुवन्ति। सः एव परमपदं प्राप्नोति। इदानीं श्रीकृष्णं वदन्ति, मम परमपदं मम परमधामं कथमस्ति नाम न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। न तत्र सूर्यस्य किरणः अस्ति न तु चन्द्रस्य न तु पावकः नाम अग्नेः। यस्मिन् पदे यस्मिन् स्थले अर्थात् यस्मिन् धामे गत्वा आगन्तुं पुनः आगन्तुं न शक्नुमः, सैव पदं मम अस्ति, सैव मम परमधामः अस्ति। अर्थात् भगवान् श्रीकृष्णः उक्तवान्, मम गृहे मम धामे तु कस्यापि प्रकाशः न पतति, पुनश्च कोऽपि मम गृहे प्रकाशः कर्तुमपि न शक्नुवन्ति। किमर्थमित्युक्ते भगवान् श्रीकृष्णः तु पुरुषेषु उत्तमः, पुरुषोत्तमः, श्रेष्ठः। एतत् सर्वं प्रकाशं तु तस्य अन्तः एव अस्ति इत्यर्थं तस्य धामस्य प्रकाशं कर्तुं कः वा शक्नुवन्ति। इदानीं परमात्मा श्रीकृष्णः अंशस्य विषये, जीवात्मा विषये किञ्चित् जानीमः। ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थाने कर्षति। जीवलोके अर्थात् अस्मिन् संसारे मम एव अंशः। कः अंशः? सः सनातन अंशः, जीवात्मा। प्रकृतेः स्थिता मनः एवं च पञ्चानि इन्द्रियाणि आकर्षणं करोति। कः आकर्षणं करोति? जीवात्मा। जीवात्मा प्रकृतौ स्थितौ मनः एवं च पञ्चानि इन्द्रियाणि आकर्षणं करोति। इदानीं जानीमः मनम् आश्रयं कृत्वा के विषयान् उपभोगं कुर्वन्ति। श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते। अत्र श्रोत्रम् अर्थात् कर्णः, चक्षुः अर्थात् नेत्रं, स्पर्शनम् अर्थात् चर्मः, रसनम् अर्थात् जिह्वा एवं च घ्राणम् अर्थात् नासिका। एते सर्वे मिलित्वा मनम् आश्रयं कृत्वा प्रकृतौ स्थितौ विषयान् उपसेवते अर्थात् भोगं करोति, उपभोगं कुर्वन्ति। मनमेव मुख्यः। मनम् आश्रयं कृत्वा एते सर्वे मिलित्वा विषयान् उपभोगं कुर्वन्ति। पुनः अत्र सूर्यस्य, शशाङ्कः, अग्नेः प्रकाशः विषये वर्णितम् अस्ति। अर्थात् यदादित्यगतं तेजो जगद्भासयते अखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विधि मामकम्। अस्य संसारस्य यः प्रकाशस्वरूपः अस्ति कः? सूर्यः। सूर्यः एव अस्य संसारस्य प्रकाशं करोति। अस्मिन् संसारे प्रकाशं ददाति कः? सूर्यः। अत्र भगवान् उक्तवान्, सूर्यस्य पार्श्वे यत् प्रकाशम् अस्ति एवं च यत् तेज चन्द्रस्य पार्श्वे अस्ति एवं च अग्नेः यत् तेजमस्ति, सूर्यस्य प्रकाशं, चन्द्रस्य एवं अग्नेः तेजं सर्वं तु मम इति जानातु। एतत् तु ज्ञातव्यं विषयमस्ति। सर्वं तु मम एव। एतत् सर्वं तु मम अन्ते एव निहितम् अस्ति। इदानीं भगवान् श्रीकृष्णः वदति, अहं कः? मम विषये जानातु, अहं कः? सर्वस्य चाहं हृदि सन्निविष्टः मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैः
रहमेव वैद्यो वेदान्तकृद्वेदविदेव चाहम्। अत्र सः वदत् सर्वेषां हृदये सर्वेषां मनसि अहमेव प्रविष्टः अस्मि, अहमेव अस्मि। मत्तः एव स्मृतिर्ज्ञानं भवति, मत्तः एव स्मरणशक्तिः भवति, एवं च तस्य विनाशः अहमेव करोमि। मत्तः एव स्मरणशक्तिः भवति, एवं च तस्य विनाशः तस्य नाशः अपि भवति। सर्वेषु वेदेषु अहमेव ज्ञातव्यतत्त्वम्, अहमेव वेदस्य प्रवर्तकः, अहमेव वेदार्थवित्, अहमेव वेदार्थवेत्ता, अहमेव सर्वम् अस्मि, मत्तः एव एतत् सर्वं। तदनन्तरं द्वाविमो पुरुषौ लोके क्षरश्चाक्षर एव च, क्षरः सर्वाणि भूतानि कुटस्थोऽक्षर उच्यते। अस्मिन् लोके अस्मिन् संसारे पुरुषद्वयं वर्तते, क्षरः अक्षरः। क्षरः कः नाम क्षरः तु सर्वाणि भूतानि अर्थात् प्राणिनः एव क्षरः। एवं च यः नाक्षरः अक्षरः, यस्य विनाशः नास्ति। प्राणिनः तु विनाशः अस्ति, शरीरस्य तु विनाशं भवति, परन्तु अक्षरः यः जीवात्मा तस्य तु विनाशं न भवति। अतः क्षर एवं च अक्षरः नाम्ना द्वौ पुरुषौ अस्मिन् संसारे स्तः। उत्तमः पुरुषोऽस्तुन्यः परमात्मेति उदाहृतः, यलोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः। परन्तु उत्तमः पुरुषः तु अन्य एकः अस्ति। क्षरः अक्षरः द्वौ पुरुषौ भवतः, परन्तु उत्तमः पुरुषः तु अन्य एकः अस्ति। सः लोकत्रयप्रवेशं कृत्वा सर्वेषां धारणं पोषणं करोति। सः एव अविनाशी परमात्मा परमेश्वरः इति नाम्ना कथ्यते। सः पुरुषोत्तमः परमात्मा परमेश्वरः कथमस्ति इदानीं जानीमः। यस्मात्क्षरमतीतोऽहमक्षरादपि चोत्तमः, अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। यः क्षरात् अतीतः अस्ति अर्थात् भिन्नम् अस्ति, पृथक् अस्ति। यः प्राणिषु भिन्नम् अस्ति, पृथक् अस्ति, परन्तु अक्षरात् तु उत्तमम् अस्ति, अर्थात् जीवात्मातः अपि सः श्रेष्ठः अस्ति। अतः सः अस्मिन् लोके एवं च वेदे, उभौ लोके एवं च वेदे पुरुषोत्तमः नाम्ना इति कथ्यते। तस्य नाम किमस्ति? पुरुषोत्तमः। इदानीं यो मामेवमसम्मूढः जानाति पुरुषोत्तमं, सः सर्वविद् भजति मां सर्वभावेन भारत। हे भारत, हे अर्जुन, हे पाण्डवश्रेष्ठ अर्जुन, यः असम्मूढः ज्ञानी मम विषये जानाति, अहं पुरुषोत्तमः इति जानाति, सः एव सर्वज्ञपुरुषः निरन्तरं मम भजनं करोति, अर्थात् मम उपासनं करोति, मह्यं प्राप्तुम् इच्छति, एवं च प्रचेष्टामपि करोति। 15 अध्यायस्य अन्तिमे भगवान् श्रीकृष्णः उक्तवान्, एतत् सर्वं भगवान् श्रीकृष्णः कस्य कृते उक्तवान्? अर्जुनस्य कृते। एतत् सर्वं सः अर्जुनस्य कृते एव उक्तवान्। इदानीं भगवान् अवदत्, इति गुह्यतमं शास्त्रमिदं मुक्तं मया नघः, एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृतश्च भारतः। हे अनघः, अनघः नाम निष्पापः। हे निष्पाप अर्जुनः, एवं रूपेण अहं गोपनीयतथ्यं तु न, अत्यन्तं गोपनीयं तथ्यं मया तु उक्तवान्। एतत् रहस्यं ज्ञात्वा, एतत् तत्त्वं ज्ञात्वा मनुष्यः ज्ञानी एवं च कृतार्थः भवतु इति मम इच्छा अस्ति, इति मम अभिप्रायः। एवं भगवान् श्रीकृष्णः उक्तवान्। भगवान् श्रीकृष्णः अर्जुनस्य कृते एव गीताज्ञानं दत्तवान्। एतत्तु सत्यमस्ति, परन्तु एतत् सर्वं ज्ञानम् अर्जुनम् आधारीकृत्य अस्मिन् संसारस्य कृते, अस्मिन् संसारे स्थितं प्राणिनां कृते तु अस्ति। एतत् सर्वं गीताज्ञानं प्राणिनः कृते एव
विधीयते। इत्यर्थम् अस्माकं जीवने गीताज्ञानस्य श्रीमद्भगवद्गीतापठने बहु लाभाः सन्ति। इत्यर्थं प्रतिदिनं नित्यरूपेण श्रीमद्भगवद्गीतायाः पठनम् एवं च पाठनं कुर्वामः चेत् अस्माकं जीवनं सुखमयं भवति। अस्मिन् अध्याये तु पुरुषोत्तमः श्रीकृष्णस्य विषये सः पुरुषेषु उत्तमः, सः एव सर्वश्रेष्ठः, सर्वम् एव तस्य मध्ये अस्ति। अस्मिन् विषये वयं ज्ञातवन्तः। इत्यर्थम् अन्तिमे अहं वदामि, आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति। अस्तु, सर्वेभ्यो नमो नमः। धन्यवादाः।